सुहृदः नमस्काराः। हिन्दीभाषातः संस्कृतभाषायाम् अनुवादः इत्यस्मिन् विषये 6 पाठाः पूर्वम् अस्माभिः श्रुताः। इदानीं 7मः पाठः अस्माभिः प्रारभ्यते। पूर्वेषु पाठेषु अस्माभिः तिङन्तपदानां ज्ञानार्थं भ्वादिगणतः आरभ्य शब्दानां गणानां प्रमुखानां धातूनां प्रमुखेषु पंचसु लकारेषु रूपाणि श्रुतानि। अस्मिन् पाठे अवशिष्टानां त्रयाणां गणानां केषाञ्चित् प्रमुखानां धातूनां रूपाणि पंचसु लडादिषु लकारेषु अस्माभिः प्रदर्श्यन्ते। गणाः सन्ति तनादिगणः, क्रियादिगणः, चुरादिगणश्च। अतः एतेषां त्रयाणां गणानां ये प्रमुखाः धातवः सन्ति तेषां रूपाणि अत्र प्रदर्श्यन्ते। तत्र सर्वप्रथमं तनादिगणीयाः धातवः प्रदर्श्यन्ते। तत्र तणादिगणीयाः धातवः ये प्रमुखाः सन्ति ते विचार्यन्ते। तत्र प्रथमं तनादिगणे यानि विशेषकार्याणि भवन्ति तानि उच्यन्ते। भवन्तो जानन्ति यथा भ्वादिगणे शप् विकरणो भवति तथा तनादिगणे शपं बाधित्वा उः विकरणो भवति। अस्मिन् विकरणे परे धातोः उपधायाः इकः गुणो भवति, अन्त्यस्य च अचः गुणो भवति। तिपि सिपि मिपि च प्रत्यये परे उकारस्य गुणः ओकारः भवति। अन्येषु प्रत्ययेषु परतः उकारस्य गुणो न भवति। तनादिगणीयेषु धातुषु विस्तारार्थकः अथवा वितानार्थकः तन धातुः वर्तते। अयं धातुः उभयपदी अस्ति, अतः परस्मैपदे आत्मनेपदे च रूपाणि भवन्ति। किंच अयं धातुः सेट् वर्तते, तस्मात् लृट् लकारे स्य प्रत्ययस्य इडागमोऽपि भवति। अस्य धातोः रूपाणि एवं भवन्ति। प्रथमं परस्मैपदे रूपाणि उच्यन्ते। तत्र लट् लकारे रूपाणि भवन्ति। प्रथमपुरुषे तनोति तनुतः तन्वन्ति, मध्यमपुरुषे तनोषि तनुथः तनुथ, उत्तमपुरुषे च तनोमि तनुवः तनुमः। एवं लोटिलकारे अस्य धातोः रूपाणि एवं भवन्ति। तनोतु तनुतां तन्वन्तु, तनु तनुतं तनुत, तनवानि तनवाव तनवाम। लङिलकारे च अस्य धातोः रूपाणि परस्मैपदे एवं ज्ञातव्यानि। अतनोत् अतनुताम् अतन्वन्, अतनोः अतनुतम् अतनुत, अतनवम् अतनुव अतनुम। विधिलिङि लकारे तु अस्य रूपाणि एवं भवन्ति। तनुयात् तनुयातां तनुयुः, तनुयाः तनुयातं तनुयात, तनुयां तनुयाव तनुयाम। लृटिलकारे सेट्कत्वात् स्य प्रत्ययस्य इडागमे कृते रूपाणि भवन्ति। तनिष्यति तनिष्यतः तनिष्यन्ति, तनिष्यसि तनिष्यथः तनिष्यथ, तनिष्यामि तनिष्यावः तनिष्यामः। आत्मनेपदे रूपाणि पुनः अस्य धातोः एवं भवन्ति। लटिलकारे रूपाणि सन्ति। तनुते तन्वाते तन्वते, तनुषे तन्वाथे तनुध्वे, तन्वे तनुवहे तनुमहे। लोटिलकारे रूपाणि सन्ति। तनुतां तन्वातां तन्वतां, तनुष्व तन्वाथां तनुध्वं, तनवै तनवावहै तनवामहै। एवं लङिलकारे रूपाणि एवं ज्ञातव्यानि। अतनुत अतन्वाताम् अतन्वत, अतनुथाः अतन्वाथाम् अतनुध्वम्, अतन्वी अतनुवहि अतनुमहि। विधिलिङिलकारे रूपाणि सन्ति। तन्वीत तन्वीयातां तन्वीरन्, तन्वीथाः तन्वीयाथां
तन्वीध्वं तन्वीय तन्वीवहि तन्वीमहि। लिटि लकारे पुनः रूपाणि भवन्ति तनिष्यते तनिष्येते तनिष्यन्ते तनिष्यसे तनिष्येथे तनिष्यध्वे तनिष्ये तनिष्यावहे तनिष्यामहे। अस्मिन् गणे द्वितीयः प्रमुखः धातुः वर्तते करणार्थकः क्रीधातुः। अयमपि उभयपदी वर्तते किंच अनिट् वर्तते। यद्यपि अयं धातुः अनिट् वर्तते तथापि लिटि लकारे स्य प्रत्ययस्य इडागमः भवति ऋद्धनोः स्ये इति सूत्रेण। अस्य धातोः परस्मैपदे रूपाणि प्रथमम् उच्यन्ते। लट् लकारे करोति कुरुतः कुर्वन्ति करोषि कुरुथः कुरुथ करोमि कुर्वः कुर्मः। लोटि लकारे रूपाणि भवन्ति करोतु कुरुतां कुर्वन्तु कुरु कुरुतं कुरुत करवाणि करवाव करवाम। लङि लकारे पुनः रूपाणि सन्ति अकरोत् अकुरुताम् अकुर्वन् अकरोः अकुरुतम् अकुरुत अकरवम् अकुर्व अकुर्म। विधिलिङि लकारे तु रूपाणि एवं ज्ञातव्यानि कुर्यात् कुर्यातां कुर्युः कुर्याः कुर्यातं कुर्यात कुर्यां कुर्याव कुर्याम। लिटि लकारे रूपाणि परस्मैपदे भवन्ति करिष्यति करिष्यतः करिष्यन्ति करिष्यसि करिष्यथः करिष्यथ करिष्यामि करिष्यावः करिष्यामः। अस्य क्रीधातोः आत्मनेपदे रूपाणि इदानीम् उच्यन्ते। तत्र प्रथमं लटि लकारे रूपाणि भवन्ति कुरुते कुर्वाते कुर्वते कुरुषे कुर्वाथे कुरुध्वे कुर्वे कुर्वहे कुर्महे। लोटि लकारे रूपाणि भवन्ति कुरुतां कुर्वातां कुर्वतां कुरुष्व कुर्वाथां कुरुध्वं करवै करवावहै करवामहै। लङि लकारे रूपाणि सन्ति अकुरुत अकुर्वाताम् अकुर्वत अकुरुथाः अकुर्वाथाम् अकुरुध्वम् अकुर्वी अकुर्वहि अकुर्महि। आत्मनेपदे विधिलिङि लकारे अस्य रूपाणि एवं ज्ञातव्यानि कुर्वीत कुर्वीयातां कुर्वीरन् कुर्वीथाः कुर्वीयाथां कुर्वीध्वं कुर्वीय कुर्वीवहि कुर्वीमहि। लिटि लकारे तु रूपाणि एवं ज्ञातव्यानि करिष्यते करिष्येते करिष्यन्ते करिष्यसे करिष्येथे करिष्यध्वे करिष्ये करिष्यावहे करिष्यामहे। इदानीं क्रियादिगणीयाः धातवः विचार्यन्ते। तत्र क्रियादिगणे यानि विशेषकार्याणि भवन्ति तानि प्रथमम् उच्यन्ते। अस्मिन् गणे धातुभ्यः सार्वधातुकलकारेषु शपं बाधित्वा श्ना विकरणो भवति। तत्र शकारस्य इत्संज्ञा अस्ति, अतः षित्वात् सार्वधातुकसंज्ञा भवति। पकारस्य इत्संज्ञा नास्ति, अतः अपित्वात् ङिद्बद्भावो भवति। ङिद्बद्भावात् धातोः उपधायाः इकः अथवा अन्त्यस्य अचः गुणनिषेधो भवति। यदि धातौ रेफः अथवा शकारः विद्यते तर्हि तस्मात् परस्य नकारस्य णत्वं भवति। श्नः शकारस्य श्नः आकारस्य हलादौ ङिति च परे ईकारः आदेशो भवति। एवं प्रकारेण एतादृशेषु विशेषकार्येषु कृतेषु एतद्गणीयधातूनां रूपाणि एवं भवन्ति। यथा अस्मिन् गणे मन्थ धातुः वर्तते मन्थनार्थकः। अयं परस्मैपदी सेट् वर्तते। अस्य धातोः रूपाणि लटि लकारे मथ्नाति मथ्नीतः मथ्नन्ति मथ्नासि मथ्नीथः मथ्नीथ मथ्नामि मथ्नीवः मथ्नीमः एतानि भवन्ति। एवं लोटि लकारे रूपाणि भवन्ति मथ्नातु मथ्नीतां मथ्नन्तु मथान मथ्नीतं मथ्नीत मथ्नानि मथ्नाव
मथनाम। लङि लकारे तु रूपाणि सन्ति अमथनात्, अमथनीताम्, अमथनन्, अमथनाः, अमथनीतम्, अमथनीत, अमथनाम्, अमथनीव, अमथनीम। विधिलिंगि लकारे पुनः रूपाणि सन्ति मथनीयात्, मथनीयाताम्, मथनीयुः, मथनीयाः, मथनीयातम्, मथनीयात, मथनीयाम्, मथनीयाव, मथनीयाम। लिटि लकारे रूपाणि भवन्ति मंथिष्यति, मंथिष्यतः, मंथिष्यन्ति, मंथिष्यसि, मंथिष्यथः, मंथिष्यथ, मंथिष्यामि, मंथिष्यावः, मंथिष्यामः। अग्रे अस्मिन् गणे बन्धनार्थकः बन्धधातुः वर्तते। अयम् अपि परस्मैपदी अनिट् वर्तते। अस्य धातोः लटि, लोटि, लङि, विधिलिङि च सर्वाणि रूपाणि तथैव भवन्ति यथा मन्थधातोः रूपाणि भवन्ति। किन्तु लिटि लकारे अस्य धातोः रूपं भिन्नं भवति। तद्यथा बन्धधातोः लिटि लकारे रूपाणि भन्त्स्यति, भन्त्स्यतः, भन्त्स्यन्ति, भन्त्स्यसि, भन्त्स्यथः, भन्त्स्यथ, भन्त्स्यामि, भन्त्स्यावः, भन्त्स्यामः। अग्रे क्रियादिगणीयाः ये उभयपदिनः धातवः सन्ति ते वर्ण्यन्ते। तत्र क्रयणार्थकः अथवा विक्रयणार्थकः क्री धातुः अस्ति। अयम् अपि उभयपदी अनिट् वर्तते। अत्र कश्चन विशेषः भवति। यतो हि धातौ रेफः विद्यते, अतः अस्मात् परस्य श्ना प्रत्ययस्य नकारस्य णत्वं भवति। अस्य धातोः परस्मैपदे रूपाणि एवं भवन्ति। लटि लकारे क्रीणाति, क्रीणीतः, क्रीणन्ति, क्रीणासि, क्रीणीथः, क्रीणीथ, क्रीणामि, क्रीणीवः, क्रीणीमः। लोटि लकारे क्रीणातु, क्रीणीतां, क्रीणन्तु, क्रीणीः, क्रीणीतं, क्रीणीत, क्रीणानि, क्रीणाव, क्रीणाम। लङि लकारे अक्रीणात्, अक्रीणीताम्, अक्रीणन्, अक्रीणाः, अक्रीणीतम्, अक्रीणीत, अक्रीणाम्, अक्रीणीव, अक्रीणीम। विधिलिङि लकारे क्रीणीयात्, क्रीणीयातां, क्रीणीयुः, क्रीणीयाः, क्रीणीयातं, क्रीणीयात, क्रीणीयां, क्रीणीयाव, क्रीणीयाम। लिटि लकारे तु क्रेष्यति, क्रेष्यतः, क्रेष्यन्ति, क्रेष्यसि, क्रेष्यथः, क्रेष्यथ, क्रेष्यामि, क्रेष्यावः, क्रेष्यामः इति रूपाणि सन्ति। बन्धधातोः अपेक्षया अस्य धातोः रूपेषु लोटि लकारे मध्यम पुरुषैकवचने रूपभेदः अस्ति। तथा हि मन्थधातोः तत्र मथान इति रूपं भवति। क्री धातोस्तु मध्यम पुरुषैकवचने क्रीणीः इति रूपं भवति। अन्यत् सर्वं परस्मैपदे समानम् अस्ति। इदानीं क्री धातोः आत्मनेपदे रूपाणि उच्यन्ते। लटि लकारे क्रीणीते, क्रीणाते, क्रीणते, क्रीणीषे, क्रीणाथे, क्रीणीध्वे, क्रीणे, क्रीणीवहे, क्रीणीमहे इति रूपाणि सन्ति। लोटि लकारे क्रीणीतां, क्रीणातां, क्रीणतां, क्रीणीष्व, क्रीणाथां, क्रीणीध्वं, क्रीणै, क्रीणावहै, क्रीणामहै इति रूपाणि सन्ति। लङि लकारे अक्रीणीत, अक्रीणाताम्, अक्रीणत, अक्रीणीथाः, अक्रीणाथाम्, अक्रीणीध्वम्, अक्रीणि, अक्रीणीवहि, अक्रीणीमहि इति रूपाणि सन्ति। विधिलिङि क्रीणीत, क्रीणीयातां, क्रीणीरन्, क्रीणीथाः, क्रीणीयाथां, क्रीणीध्वं, क्रीणीय, क्रीणीवहि, क्रीणीमहि इति रूपाणि सन्ति। लिटि लकारे तु क्रेष्यते, क्रेष्यते, क्रेष्यन्ते इति रूपाणि भवन्ति। एवं उभयपदी धातुषु अग्रिमः धातुः अस्ति ग्रहधातुः, यस्य अनेके अर्थाः भवन्ति। आग्रहः, निग्रहः, अनुग्रहः, विग्रहः इत्यादि।
अयं धातुः सेट् वर्तते। अत्र विशेषः अस्ति, अस्य धातोः रेफस्य सम्प्रसारणं ऋडिकारो भवति। ऋडिकारात् परस्य श्ना प्रत्यय नकारस्य णकारः आदेशो भवति। अतश्च गृह इत्यस्य परस्मैपदे सार्वधातुकलकारेषु रूपाणि मन्थधातुवत् भवन्ति इति ज्ञेयम्। यथा लटिलकारे परस्मैपदे रूपाणि गृह्णाति, गृह्णीतः, गृह्णन्ति इत्यादि, लोटिलकारे गृह्णातु, गृह्णीतां, गृह्णन्तु इत्यादि, लङिलकारे अगृह्णात्, अगृह्णीताम्, अगृह्णन् इत्यादि, विधिलिङिलकारे गृह्णीयात्, गृह्णीयातां, गृह्णीयुः इत्यादि। लृटिलकारे तु ग्रहीष्यति, ग्रहीष्यतः, ग्रहीष्यन्ति इत्यादीनि रूपाणि भवन्ति। लृटि अयं विशेषः अस्ति यत् तत्र सम्प्रसारणं न भवति, किन्तु ग्रह इत्यस्यैव रूपं भवति। तत्र च इडागमस्य इकारस्य दीर्घोऽपि भवति। अस्य धातोः आत्मनेपदे रूपाणि इदानीम् उच्यन्ते। लटिलकारे गृह्णीते, गृह्णाते, गृह्णते इत्यादि रूपाणि भवन्ति। लोटिलकारे गृह्णीतां, गृह्णातां, गृह्णताम् इत्यादि रूपाणि। लङिलकारे अगृह्णीत, अगृह्णाताम्, अगृह्णत इत्यादि रूपाणि। विधिलिङि गृह्णीत, गृह्णीयातां, गृह्णीरन् इत्यादि रूपाणि। लृटिलकारे तु ग्रहीष्यते, ग्रहीष्येते, ग्रहीष्यन्ते इत्यादि रूपाणि भवन्ति। अस्मिन् गणे ज्ञानार्थकः ज्ञाधातुः अस्ति। अयमपि उभयपदी वर्तते। अस्य धातोः सार्वधातुकलकारेषु जा इति आदेशे कृते जा इत्यस्य क्रीधातुवद् रूपाणि भवन्ति इति ज्ञातव्यम्। अत्र रेफषकाराभावात् नकारस्य णत्वं न भवति इति क्रीधातोः अपेक्षया विशेषः अस्ति। अस्य धातोः प्रथमं परस्मैपदे रूपाणि प्रदर्श्यन्ते। तत्र लटिलकारे जानाति, जानीतः, जानन्ति इत्यादि। लोटिलकारे जानातु, जानीतां, जानन्तु इत्यादि। लङिलकारे अजानात्, अजानीताम्, अजानन् इत्यादि। विधिलिङिलकारे जानीयात्, जानीयातां, जानीयुः इत्यादि। लृटिलकारे तु ज्ञास्यति, ज्ञास्यतः, ज्ञास्यन्ति इत्यादि रूपाणि भवन्ति। अस्य धातोः आत्मनेपदे रूपाणि एवं ज्ञातव्यानि। लटि जानीते, जानाते, जानते इत्यादि। लोटि जानीतां, जानातां, जानताम् इत्यादि। लङि अजानीत, अजानाताम्, अजानत इत्यादि। विधिलिङि जानीत, जानीयातां, जानीरन् इत्यादि। लृटि तु ज्ञास्यते, ज्ञास्येते, ज्ञास्यन्ते इत्यादि रूपाणि भवन्ति। इदानीं चुरादिगणीयाः धातवः उच्यन्ते। अस्य गणस्य धातुभ्यः स्वार्थे अणिच् प्रत्ययो भवति। तस्य अणित्वात् तस्मिन् परे धातोः उपधायाः इको गुणो भवति। अन्त्यस्य अचो वृद्धिर्भवति। यथा चुर् धातुः अस्ति, तत्र उपधा अकारो विद्यते, तस्य गुणः ओकारो भवति। ततः चोरी इति धातुः जायते। तस्मात् धातोः णिच् प्रत्ययान्तात् शप् विकर्णो भवति। तस्मिन् परे चोरी इति धातोः इकारस्य गुणे एकारे तस्य च अयादेशे कृते चोरय इत्यस्य रूपाणि तथैव भवन्ति सर्वेषु सार्वधातुकलकारेषु यथा भ्वादिगण पठित धातूनां रूपाणि भवन्ति। किंच चुरादिगणीयाः नियन्ताः ये धातवः सन्ति ते सर्वे सेटः सन्ति। अतः लृटिलकारे स्य प्रत्ययस्य इडागमोऽपि भवति। तस्मिन् परे णेः इकारस्य गुणे एकारे अयादेशो भवति। अतस्य णयन्तानां चोरय इत्यादीनां सर्वेषां चुरादिधातूनां रूपाणि उक्तेषु लडादिषु पंचसु लकारेषु तथैव भवन्ति यथा परस्मैपदे भ्वादिगणीय हस धातोः रूपाणि भवन्ति।
आत्मनेपदे च यथा भ्वादिगणीय सह धातोः रूपाणि भवन्ति तथैव रूपाणि आत्मनेपदे चोरय धातोः भवन्ति इति ज्ञातव्यम्। तद् यथा चुर धातोः परस्मैपदे रूपाणि प्रथमम् उच्यन्ते। लटि लकारे चोरयति, चोरयतः, चोरयन्ति, चोरयसि, चोरयथः, चोरयथ, चोरयामि, चोरयावः, चोरयामः। लोटि लकारे चोरयतु, चोरयतां, चोरयन्तु, चोरय, चोरयतं, चोरयत, चोरयाणि, चोरयाव, चोरयाम। लङि लकारे अचोरयत्, अचोरयताम्, अचोरयन्, अचोरयः, अचोरयतम्, अचोरयत, अचोरयम्, अचोरयाव, अचोरयाम। विधिलिङि लकारे चोरयेत्, चोरयेतां, चोरयेयुः, चोरयेः, चोरयेतं, चोरयेत, चोरयेयं, चोरयेव, चोरयेम। लिटि तु चोरयिष्यति, चोरयिष्यतः, चोरयिष्यन्ति इत्यादि रूपाणि भवन्ति। एवमेव अस्य धातोः आत्मनेपदे रूपाणि एवं ज्ञातव्यानि। लटि लकारे चोरयते, चोरयेते, चोरयन्ते, चोरयसे, चोरयेथे, चोरयध्वे, चोरये, चोरयावहे, चोरयामहे। लोटि लकारे चोरयतां, चोरयेतां, चोरयन्तां, चोरयस्व, चोरयेथां, चोरयध्वं, चोरयै, चोरयावहै, चोरयामहे। लङि लकारे अचोरयत, अचोरयेतां, अचोरयन्त, अचोरयथाः, अचोरयेथां, अचोरयध्वं, अचोरये, अचोरयावहि, अचोरयामहि। विधिलिङि लकारे चोरयेत, चोरयेयातां, चोरयेरन्, चोरयेथाः, चोरयेयाथां, चोरयेध्वं, चोरयेय, चोरयेवहि, चोरयेमहि। लिटि लकारे चोरयिष्यते, चोरयिष्येते, चोरयिष्यन्ते, चोरयिष्यसे, चोरयिष्येथे, चोरयिष्यध्वे, चोरयिष्ये, चोरयिष्यावहे, चोरयिष्यामहे। एवमेव चिन्तनार्थकः चिन्तधातुः वर्तते उभयपदी सेट्। अस्य धातोः रूपाणि चुर्धातोः बदेव ज्ञेयानि। तद्यथा लटि चिन्तयति, चिन्तयतः, चिन्तयन्ति इत्यादि, लोटि चिन्तयतु, चिन्तयतां, चिन्तयन्तु इत्यादि, लङि अचिन्तयत्, अचिन्तयतां, अचिन्तयन् इत्यादि, विधिलिङि चिन्तयेत्, चिन्तयेतां, चिन्तयेयुः इत्यादि, लिटि तु चिन्तयिष्यति, चिन्तयिष्यतः, चिन्तयिष्यन्ति इत्यादि। एवमेव कथनार्थकस्य कथधातोः सेटः, भक्षणार्थकस्य भक्षधातोः सेटः अपि सर्वाणि रूपाणि तथैव ज्ञातव्यानि। एवं प्रकारेण दशानां गणानां प्रमुखानां धातूनां रूपाणि अस्माभिः प्रदर्शितानि। दशसु गणेषु पठिताः ये धातवः सन्ति तेभ्यः सर्वेभ्यः प्रेरणायाम् अर्थे णिच् प्रत्ययः भवति। णिच् प्रत्ययान्तानाम् अपि सर्वेषां धातूनां रूपाणि तथैव भवन्ति यथा चुरादिगणपठितस्य चुर्धातोः रूपाणि भवन्ति। सर्वेभ्यः सर्वगणपठितेभ्यः धातुभ्यः णिच् प्रत्ययो भवति। तस्मिन् प्रत्यये परे धातोः अन्त्यस्य अचो वृद्धिः, उपधायाश्च इको गुणो भवति। यथा भूधातोः णिचि उकारस्य औकारे वृद्धौ आवादेशे च कृते भावि इति अण्यन्तधातुर्जायते। तथैव क्रीधातुः वर्तते, तस्मात् णिचि ऋडिकारस्य वृद्धौ आर् आदेशे कारि इति धातुर्जायते। सार्वधातुकलकारेषु शपि प्रत्यये तस्मिन् परे णिजन्तस्य इकारस्य एकारे गुणे एकारस्य अयादेशे च कृते चोरय इतिवत् भावय इति धातोः कारय इति धातोश्च सर्वाणि रूपाणि उक्तेषु लकारेषु ज्ञेयानि। तद् यथा ण्यन्त कारिधातोः परस्मैपदे रूपाणि एवं भवन्ति। लटि कारयति, कारयतः, कारयन्ति इत्यादि, लोटि कारयतु, कारयतां, कारयन्तु इत्यादि, लङि अकारयत्, अकारयताम्, अकारयन् इत्यादि, विधिलिङि कारयेत्,
कारयेतां कारयेयुः इत्यादि। लृटि तु कारयिष्यति कारयिष्यतः कारयिष्यन्ति इत्यादि। एवम् एव आत्मनेपदे अपि रूपाणि ज्ञातव्यानि। लटि कारयते कारयेते कारयन्ते इत्यादि। लोटि कारयतां कारयेतां कारयन्ताम् इत्यादि। लङि अकारयत अकारयेताम् अकारयन्त इत्यादि। विधिलिङि कारयेत कारयेयातां कारयेरन् इत्यादि। लृटि तु कारयिष्यते कारयिष्येते कारयिष्यन्ते इत्यादि रूपाणि भवन्ति। एवं प्रकारेण अस्माभिः एषु पाठेषु भुवादिगणम् आरभ्य चुरादिगणपर्यन्तानां किञ्च ण्यन्तानाम् अपि धातूनां प्रमुखानां प्रमुखेषु पञ्चसु लकारेषु रूपाणि अधिगतानि। सहैव प्रेरणार्थक णिजन्तधातूनाम् अपि रूपविषये चर्चा अस्माभिः विहिता। एवं प्रकारेण तिङन्तपदज्ञानार्थं धातूनां रूपाणि दर्शितानि। ततः प्रागेव सुबन्तपदानां ज्ञानार्थम् अकारान्त इकारान्त उकारान्त इत्यादीनाम् अजन्तानां हलन्तानां च शब्दानां त्रिषु लिङ्गेषु रूपाणि अस्माभिः प्रदर्शितानि। तथा च सुबन्तपदज्ञानैः तिङन्तपदज्ञानैश्च सह अस्माभिः सौकर्येण हिन्दीभाषातः संस्कृतभाषायाम् अनुवादो विधातुं शक्यते। तत्र अनुवादकाले इदम् अवश्यं ध्यातव्यं यत् कर्तृवाच्ये कर्तरि प्रथमा कर्तव्या कर्मणि द्वितीया विभक्तिः कर्तव्या। तिङन्तपदे पुरुषवचने च कर्तुरनुसारं प्रयोक्तव्ये, किन्तु कर्मवाच्ये कर्मणि प्रथमा विधातव्या कर्तरि तृतीया विधातव्या। पुरुषवचने च तिङन्तपदे कर्मानुसारं विधातव्ये। भाववाच्ये तु कर्म नैव भवति कर्तरि तृतीया भवति। तिङन्तक्रियापदे च केवलं प्रथमपुरुषैकवचनम् एव भवति। एवम् अन्येषु कारकेषु करणे तृतीया भवति, संप्रदाने चतुर्थी भवति, अपादाने पंचमी भवति, अधिकरणे सप्तमी भवति। संबंध परिचयार्थं षष्ठी विधीयते। एभिः विषयैः सह अयं पाठः अत्रैव विरामं नीयते। ओम